गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सेदसादनम् शङ्कररूपेण मतिचित्तं वङ्गेशसमभूत्यया किङ्करेयस्य सामान्या शङ्कराचार्यमाश्रये प्रह्लादवरदो देवो यो नृसिंहः नृसिंहोपासकं नित्यं तं नृसिंहगुरुं भजे श्रीसच्चिदानन्दशिवाभिनव्य नृसिंहपादत्यभिधान्यतीन्द्रान् विद्यानिधीन् मन्त्रनिधीन् सदा अनुष्ठान् हरे मानः शम्भुलोकान् सदात्मध्याननिरतं शिशयेत् कल्पनान्मुखम् नौमि शास्त्रेषु निष्णातं चन्द्रशेखरभारतीं विवेकिनं महाप्रज्ञं दैव्योधार्यक्षमानिधिं सदा विनमपूर्वन्तं विद्यातीर्थगुरुं भजे अज्ञानां जाह्नवीतीर्थं विद्यातीर्थं विवेकिनां सर्वेषां सुखदं तीर्थं भारतीतीर्थमाश्रये विद्याविनयसम्पन्नं वेदराजं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विदुषेखरभारतीं न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानुषम् परेण नाकं निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृताः परिमुच्यन्ते सर्वे दक्षिणं निपापं परमेष्मभूतं यत्पुण्डरीकं पुरमध्यसक्तस्थं तत्रापि दग्रं गगनं विशाखस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते तत्प्रतिष्ठितः तस्य प्रकृतिरेनस्य यः परः महेश्वरः श्रीमद्परमानन्दराजाचार्यवर्या पदवाक्यप्रमाणपारावारपारेण यमनियमासनप्राणायामप्रत्याहारधारणाध्यात्माद्रष्टाङ्गयोगानुष्ठाननिष्ठा तमश्चक्रवर्ती श्रीशङ्कराचार्यगुरुपरम्परा प्राप्त षड्दर्शनस्थापनाचार्य व्याख्यानसिंहासनाधीश्वर सकलनिगमागमसारहृदय साङ्ख्यत्रयप्रतिपादक वैदिकमार्गप्रवर्तक सर्वतन्त्रस्वतन्त्र आदिराजधानी विद्यानगरमहाराजधानी कर्नाटक सिंहासन प्रतिष्ठापनाचार्य श्रीमद्राजाधिराजगुरु भूमण्डलाचार्य ऋष्यशृङ्गपुरवराधीश्वर तुङ्गभद्रातीरवासी श्रीमद्विद्याशङ्करपादपद्माराधक श्रीमज्जगद्गुरो श्रीमदभिनवविद्यातीर्थमहास्वामि गुरुकरकमलसञ्जाता श्रीमज्जगद्गुरो श्रीभारतीतीर्थमहास्वामिनां तत्करकमलसञ्जाता श्रीमज्जगद्गुरो श्रीशेखरभारती महास्वामिनां च चरणारविन्दयोः साष्टाङ्गप्रणामान् समर्पयामः। दीर्घतमा मामते